ॐ मधुवातारिताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्दोघधीः मधुनक्तमुतो खसो मधुमत्वपार्थिवगुंरजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्यः माधवीर्गावो भवन्तु नः मधस्नानं समर्पयामि लक्ष्मीपतिवेङ्कटेशाय नमः मधस्नानं समर्पयामि ॐ मधुवातारिताय ते मधुक्षरन्ति सिन्धवः माधवीर्नः सन्दोघधीः मधुनक्तमुतो खसो मधुमत्वपार्थिवगुं राजः मधुद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमाम् अस्तु सूर्यः माधवीर्गावो भवन्तु नः लक्ष्मीपतिवेङ्कटेशाय नमः मधस्नानं समर्पयामि तिरुमल निवासा वेङ्कटरमण गोविन्द गोविन्द अनन्तकुलजानाथ रक्षका गोविन्द